अहम मुखेन वदामि, अहम अंगुल्या दर्शयामि, हस्तः अस्ति, अहम हस्तेन स्वीकरोमि, अहम नेत्रेण पश्यामि, अहम मस्तिष्केन चिन्तयामि, मस्तिष्कः मस्तिष्केन, हस्तः दण्डः शिलाखण्डः दण्डदीपः दीपः चषकः अर्गलं द्वारम् असन्दः वस्त्रं नेत्रं उपनेत्रं हस्तः किन्तु माला मालया मालया माला मालया सीता मापिका पेटिका वाटिका वाटिका वाटिकया अग्नि हाँ वाटिकया द्विचक्रिका द्विचक्रिकया अहम द्विचक्रिकया विद्यालयं गच्छामि, अहम यानेन नागपुरं गच्छामि, अहम रेलयानेन इतः चेम्बूरं गच्छामि, कुतः इतः इतः रेलयानेन चेम्बूरं गच्छामि। भवन्तः केन कया च किं किं कुर्वन्ति? अहं हस्तेन भोजनं खादामि, स्वीकरोमि, खादामि मुख्यम् उत्तमम्। अन्यत् अहं इतेन गृहं गच्छामि, इतः गृहं गच्छामि, केन कया च चक्रिकया द्विचक्रिकया गृहं गच्छामि। हाँ घटी अस्ति, घटी अहम घट्या समयं पश्यामि, मैं घड़ी से समय देखता हूँ, अहम घट्या समयं पश्यामि। ये वो खिड़की है ना, वातायन वातायनेन वायुः आगच्छति, यानेन वाहनेन चेम्बूरं गच्छामि। उत्तमम्। अहम नेत्रेण दर्शनं करोमि, हाँ चरणेन नृत्यं करोमि, उत्तमम्। गृहं गच्छामि, उत्तमं, हाँ उत्तमं। हाँ अन्यत् द्वारेण आगच्छामि, उत्तमं। लेखन्या लिखामि, लेखन्या लेखन्या संस्कृतम्। अहं उपनेत्राणि उपनेत्रेण मन्दिरतः आगतवान्, मन्दिरतः आगतवान्, इतः मन्दिरं गच्छामि ततः आगतवान्। अहं नासिकया जिघ्रामि, श्वास लेते द्वारेण गच्छामि, सुगन्धं जिघ्रामि, अहं नासिकया सुगन्धं स्वीकरोमि, लेते नासिकया पुष्पस्य सुगन्धं स्वीकरोमि, वही है ना। हाँ मालया जपं करोमि, जिह्वया पानकं पिबामि, जिह्वया पानकं पिबामि। हाँ अस्तु। रामः वनं गतवान्, लक्ष्मणः अपि गतवान्, लक्ष्मणः रामेण सह वनं गतवान्। लक्ष्मणः केन सह वनं गतवान्? रामेण सह वनं गतवान्। सीता केन सह वनं गतवती? रामेण सह, रामेण लक्ष्मणेन च सह वनं गतवती, वनं गतवान्। हाँ उत्तमं। सह जनन्या सह पाठशालां गच्छति, पाठशाला बालकः जनन्या सह पाठशालां गच्छति। हाँ
मृदुलया सह मंदिरं गच्छति। उत्तमम्। गुरुणा सह गतवान्। उत्तमम्। मित्रेण सह पाठशाला। उत्तमम्। हाँ तर्हि सः तत्र कुत्र आगच्छति? सः आवश्यकम्। सः अहं तया सह उपविशामि। अहम् एतया सह उपविशामि। निशा अस्ति, अहं निशया सह उपविशामि। अहं लक्ष्म्या सह उपविशामि। हाँ उत्तमम्। तत्त्वदर्शिना सह। उत्तमम्। जनकेन सह। पित्रा सह वदति। वो बहुत कठिन है। जनकेन सह वदति। जनकः जननी, जननी माता, जनकः पिता। हाँ उपनेत्रेण पश्यामि। पत्रं मालया कुर्मः। पुष्पेण सह कथं ऐसे पुष्प के साथ पत्रं पुष्पेण सह पत्रं योजयित्वा माला निर्माणं कुर्मः। बहुत कठिन है आपका वाक्य। अहं लेखन्या लिखामि। सह अहं हाँ पुत्रेण सह पुत्र्या सह च आरतिं करोमि। अच्छा ग्रामे अपि गच्छति। न लेखन्या पत्रं लिखामि। हाँ एकवारं वदामः। अहं लेखन्या विना न लिखामि। अहं लेखन्या विना न लिखामि। मैं लेखनी के बिना नहीं लिखता। हाँ तो भवन्तः जलेन विना न जीवामि। हाँ अन्यत् भवन्तः केन विना कया विना किं किं न कुर्वन्ति? न पश्यामि। उत्तमम्। अच्छा उत्तमम्। हम सब मिलते हैं। प्राणवायुना विना न जीवामः। हाँ नासिकया विना अस्तु हाँ न जीवनामि। उत्तमं। हाँ जलेन विना मराठीत बोलले तर मला आणखी चांगलं वाटेल तेवढंच। हाँ तर्हि न जीवितुं शक्नोमि। न जीवामि समाप्तम्। पुत्र्या विना पुत्र्या विना हाँ उत्तमम्। कृष्णेन विना न जीवामि। भोजनेन विना न जीवामि। न गच्छामि। कार्यालयं न गच्छामि। न पश्यामि। हाँ अग्निना विना आरतिं न करोमि। दीपेन विना दीप है ना दीपेन विना आरतिं न करोमि। हाँ धनेन विना वस्तु न क्रीणामि। धनेन विना वस्तु न क्रीणामि। अन्यत् किं किं न कुर्वन्ति? केन विना कया विना च? नेत्रेण विना न करोमि। एकवारं पुस्तकेन विना न पठामि। उपनेत्रेण विना न पश्यामि। उत्तमम्। न वद तथा कथं? शृणोमि। नहीं दिया तो अच्छा
अर्पणेन विना अर्पणेन विना प्रसादं न खादामि हम संस्कृत भाषेन बिना न संभाषण न करा न करोमि उत्तमं जपेन विना जीवामि हाँ अहम् अग्निना विना अग्निना अग्नि हाँ अग्निना विना हम अग्निना विना भोजनं न पचामि अहम पुस्तकेन विना पाठ न पठामि पाठं न पठामि हाँ एकवारं वदामः सः विना सः विना अद्य चित्रपटं दृष्टवन्तः चित्रपटं के दृष्टवन्तः वार्ताः के दृष्टवन्तः वार्ताः न्यूज़ पेपर कौन पढ़े टीवी रोटी आसीत् अद्यतन भोजने रोटी आसीत् रोटी काय पत्रं वृत्तपत्रे अद्यतन वृत्तपत्रे इति वार्ता आसीत् हाँ इति हेडलाइन आसीत् उत्तमम् हाँ सोचो हाँ अद्यतन दिने किं किम् अभवत् अन्नं खादितवती कार्यालये अद्यतन कार्यालये सभा आसीत् हाँ अद्यतन वर्गे उपविष्टवान् कुत्र उपविष्टवान् वर्गे पुस्तके अस्ति अद्यतन पुस्तकं कार्यालये अस्ति विद्यालय के भी पुस्तक में नहीं होता है हाँ हाँ पठामि उत्तमं हाँ अन्य अद्यतन हाँ अद्यतन ह्यः क्या ह्यस्तन अद्यतन ह्यः ह्यस्तन श्वः श्वस्तन एकवारं वदामः अद्यतन ह्यस्तन श्वस्तन अद्यतन ह्यस्तन श्वस्तन पूर्वतन इदानीन्तन पूर्वतन इदानीन्तन वाक्यं वदन्ति वा पूर्वतन इदानीन्तन ह्यस्तन बालकाः अद्यतन युवकाः पूर्वतन प्रधानमंत्री अटल बिहारी वाजपेयी आसीत् इदानीन्तन मंत्री मनमोहन सिंह इदानीन्तन प्रधानमंत्री मनमोहन पूर्वं नासी इदानीम् अस्ति पूर्वतन पद्धति पत्राचारः आसीत् इदानीन्तन पद्धति दूरवाणी अस्ति पूर्वतन पद्धति आसीत् पूर्वतन पद्धति पत्राचार मतलब पत्र भेजते थे इदानीन्तन दूरवाणी मैसेज करते हैं आने तो मत पूर्वतन हाँ इदानीन्तन संस्कृत संभाषण करितवान् पूर्वतन जनाः संस्कृत संभाषणं कुर्वन्ति स्म इदानीन्तन जनाः संस्कृत संभाषण न कुर्वन्ति हाँ उत्तमम् इसका मतलब समझ गए पूर्वतन जनसंख्या हाँ न्यूना आसीत् इदानीन्तन लोकसंख्या बहु अस्ति पूर्वतन देशस्य पूर्वतन लोकसंख्या बहु आसीत् इदानीन्तन लोकसंख्या किंचित अस्ति हाँ उल्टा हो गया ये बराबर है ये कैसे बोलेंगे पूर्वतन भारत सोने की चिड़िया थी भारत देशः पूर्वं सोने की चिड़िया आसीत् सुवर्णस्य चटका आसीत् इदानीं नास्ति
पूर्वं दूरदर्शनं नासीत् इदानीम् अस्ति स्म मध्ये क्या? होता था होता था स्म मतलब होता था कृष्ण नवनीत खाते थे कृष्णः नवनीतं खादति स्म जो पठति लिखति गच्छति आगच्छति है ना उसके आगे स्म जोड़ना है वाक्य बनता है पूर्वतन न जाए मतलब क्या है इसका पहले जाए नहीं जाए स्म इदानीन्तन महिलाः सर्वत्र गच्छन्ति पूर्वतन पूर्वतन वेशः पूर्वतन वेशभूषा श्रेष्ठा आसीत् इदानीन्तन वेशभूषा आधुनिकी अस्ति फैशन् हाँ द्विचक्रिका आसीत् इदानीन्तनयानं रेलयानम् अस्ति एकवारं वदामः इदानीन्तन ह्यस्तन श्वस्तन अद्यतन पूर्वतन इदानीन्तन अहं गतसप्ताहे कार्यालयं गतवान् आगामि सप्ताहे न गमिष्यामि हाँ भवन्तः गतसप्ताहे किं किं कृतवन्तः गतसप्ताहे गतमासे गतवर्षे अस्माकं ग्रामे अकालः आसीत् अस्माकं ग्रामे अकालः आसीत् हाँ आगामी वर्षे न भविष्यति गतवर्षे गतमासे पठितवती इदानीं आगामी सप्ताहे पठिष्यामि हाँ हाँ अन्य सा हाँ गतमासे संस्कृतं पठति पठितवती आगामी मासे स्पेनिश पठति हाँ अस्तु अस्तु राजस्थानम गतवती ये जब तक बोलती है तब तक आप सोचते क्यों नहीं हो जब तक मैं आपको बोलूंगा तब आप सोचना आरंभ करते हैं गतवान आगामी मासे जगन्नाथपुरी पुरीं गमिष्यामि गतमासे सोच लीजिए तिथि आसीत् अच्छा वाढदिवसं न कृतवती जन्मदिनं हाँ आगामी मासे करिष्यामः गतसप्ताहे चेन्नईं गतवान् आगामी बेंगलुरु गच्छामि हाँ भगवद्गीतां पठितवान् आगामी मासे भागवतं पठिष्यामि हाँ अन्य अहं बाल्यकाले पठामि स्म इदानीं न पठामि अहं पाठयामि बाल्यकाले अहं पठामि स्म अहं प्रतिदिनं विद्यालयं गच्छामि स्म मैं वहीं करता था ऐसे आप क्या क्या करते थे हम बाल्यकाले क्रीडामि स्म उत्तम अन्य जो पठति लिखति है ना वहाँ पे उसके आगे स्म जोड़ना है वाक्य बनता है हाँ तारुण्य विद्या महाविद्यालय गच्छामि स्म हाँ उत्तम बाल्यकाले खो क्रीडामि स्म दुग्धं पिबामि स्म वाह स्म पिबामि स्म हाँ ना वो है ना वो पहली पंक्ति हाँ
क्रीडामि स्म उत्तमम् अहं बाल्यकाले सुरपाट्या क्रीडा अच्छा सुरपाट्या क्रीडामि स्म उत्तमम् अयम् उच्चैः वदामि स्म उत्तमं हा अहं बाल्यकाले विद्यालये गच्छामि स्म। शिक्षकं ताडयामि स्म अद्यतनदिने किं किम् अभवत् अद्यतनदिने स्नानम् अभवत् भोजनम् अभवत् पठनम् अभवत् ध्यानम् अभवत् जपम् अभवत् किं किम् अभवत् कृपया मोबाइल साइलेंट प्लीज हाँ किं किम् अभवत् अर्चना अभवत् अद्यतनदिने किं किम् अभवत् गतमासे किं किम् अभवत् गतवर्षे किं किम् गतवर्षे अकालः अभवत् तो 2009 से उसमें वो आतंकवादी हमला हुआ था ना हाँ स आतंकवादः अभवत् किं किम् अभवत् बॉम्ब स्फोटः अभवत् गौरपूर्णिमा हाँ गौरपूर्णिमा अभवत् हुई हुआ क्या हाँ? सुनामी अभवत् उत्सवः अभवत् किं किम् अभवत् मम जन्मः अभवत् मुझे ऐसा बोलना है कि ये प्रेषयति है ना किसी को भेजना है आपको तो उसको कैसे सेंटेंस मतलब मतलब किसी को भेजना है हाँ तो अहं पत्रं प्रेषयामि हाँ गतमासे पुष्पाभिषेकः अभवत् क्रीडा अभवत् स्वातन्त्र्यदिनम् अभवत् गतमासे वर्षा हाँ गतमासे वर्षा अभवत् गतवर्षे दीपावली अभवत् गतवर्षे गारा अभवत्। अच्छा गारा अभवत् हिमं गतमासे भौतिक क्या हाँ? जन्मदिन क्या जन्मदिनं जन्मदिनं गतमासे जन्मदिनम् अभवत् उत्तमम् अन्यत् हाँ वदन्तु अभवत् रामः अभवत् कृष्णः अभवत् गीतावचनम् अभवत् कुरुक्षेत्रे युद्धम् अभवत् लङ्कायां युद्धम् अभवत् लङ्कादहनम् अभवत् रावणमरणम् अभवत् हनुमानस्य जन्मम् अभवत् हाँ वर्ल्ड वॉर अभवत् अन्यत् किं किम् अभवत् हाँ एकमस्ति कस्य पिता दशरथः दर्शनं कुर्मः अहं मन्दिरं गत्वा दर्शनं करोमि अहं पाठशालां गत्वा पठामि अहं कार्यालयं गत्वा कार्यं करोमि अहं शिबिरम् आगत्य पठामि गत्वा आगत्य बैठकर पढ़ता हूँ हाँ अब मैं ऐसे करूँगा मैं थक गया अभी हो गया और अहं स्नानं कृत्वा पूजां करोमि कार्यं करोमि भोजनं करोमि शिबिरम् आगत्य संस्कृतं पठामि जलं पिबामि हाँ हाँ मृदुला जी अच्छा भवती मृदुला द्वयमपि तर्हि दोनों भी वाक्य बोलेंगे अभी भोजनं कृत्वा जलं पिबामि तुम्हारा मन है तुम्हारा उसमें और उसके बाद बालकः ग्रामं गत्वा पठति बालकः ग्रामं गत्वा पठति बालकः ग्रामं गत्वा लिखति इधर का है ना ये इसका एक इसमें से कोई भी एक उठा उत्तम गतमासे आगतः संस्कृतं पठिष्यामि और उद्यम के लिए मी
आमह लगाना है। जैसे अहम के साथ हमेशा मी आएगा। अहम पठामि, लिखामि, गच्छामि, आगच्छामि, वदामि, स्थापयामि, जानामि, ज्ञानामि किमपि अस्तु, मी लगेगा। भवान पठति, भवती पठति, ती लगेगा। दूसरा रहेगा तो ती स्पष्ट। बालकाः प्रेषयित्वा क्रीडति। बालकाः प्रेषयित्वा क्रीडन्ति। अहम सखी सह सख्या सह मिलितवती। उत्तमम्। हाँ, इदानीं दूरदर्शनं दृष्ट्वा पठति। उत्तमं। दूरदर्शनं दृष्ट्वा पठति। टीवी देखकर पढ़ता है। हाँ। और श्लोकम श्रुत्वा लिखा, मतलब श्लोक सुन के लिखता हूँ। हो गया? हाँ, अस्तु। इदानीं कस्य पिता वसुदेवः? कस्य पिता वसुदेवः? मैं जो भी बोलूंगा उसको ध्यान से सुनने के लिए आप सिद्ध रहे। कस्य पिता वसुदेवः? कस्य पुत्रः प्रद्युम्नः? कृष्णस्य पुत्रः प्रद्युम्नः। प्रद्युम्नस्य पिता कः? प्रद्युम्नस्य पिता कृष्णः। प्रद्युम्नः कृष्णः, वसुदेवः कृष्णः, किंतु वसुदेवस्य पौत्रः प्रद्युम्नः। वसुदेवस्य पौत्रः प्रद्युम्नः। स्पष्टं? कस्य पौत्रः प्रद्युम्नः? प्रद्युम्नस्य पितामहः वसुदेवः। कस्य पितामहः वसुदेवः? हाँ, कस्य पितामहः? हाँ, लवस्य पितामहः दशरथः। रामस्य भ्राता लक्ष्मणः, भरतः च अस्ति। उत्तमम्। हाँ, पांडवानां पितामहः भीष्मः। पितामहः प्रद्युम्नस्य पितामही देवकी। पितामहः पितामही, प्रद्युम्नस्य पितामही देवकी। स्पष्टं? प्रद्युम्नस्य पितामही देवकी। कृष्णः अस्ति, कंसः अस्ति। कृष्णस्य मातुलः कंसः। मातुलः कंस है ना? कंस का और कृष्ण का रिश्ता। कृष्णस्य मातुलः कंसः। कृष्णस्य मातुलः कः? कृष्णस्य मातुलः कंसः। कृष्णस्य माता यशोदा। मातुलः। हाँ, कंसस्य भगिनेयः कृष्णः। भगिनेयः कृष्णः। हाँ, कृष्णस्य भगिनेयः कृष्णः। हाँ, शकुनेः भगिनेयः दुर्योधनः। हाँ, हाँ, स्पष्टमस्ति? हाँ, इदानीं लवः पश्यामः। लवस्य पितृव्यः लक्ष्मणः। लवः अस्ति, पितृव्यः लक्ष्मणः। पितृव्यः, पहले मैं मेरा सुन लीजिए, उसके बाद बोलिए। लवस्य पितृव्यः लक्ष्मणः। लवस्य पितृव्या, लवस्य पितृव्या उर्मिला। लवस्य का उर्मिला? लवस्य पितृव्या उर्मिला। लवस्य लक्ष्मणस्य भ्रातृयः। लवस्य भ्रातृयः न, लक्ष्मणस्य भ्रातृयः लवः। भ्रातृयः
भाई का बेटा, भतीजा बोलते हैं ना उसको। भ्रातृयः। हाँ, अस्तु तत् लवः अस्ति, जनकः अस्ति। लवस्य मातामहः जनकः। लवस्य मातामहः जनकः। पितामहः मातामहः। जनकस्य लवस्य मातामही धर्मसुंदरी। किसी को पता नहीं होगा मुझे। लवस्य मातामही धर्मसुंदरी अस्ति। हाँ, लवस्य पितामही कौसल्या। लवस्य पितामही का कौसल्या। लवस्य पितामही कौसल्या। मातामही पूर्ण वाक्यम। इदानीम् अहं प्रश्नं करोमि। लवस्य पितृव्यः कः? पुत्री, पुत्रः, पुत्री। जनकः, जननी, जनकः, जननी। मातामहः, मातामही, मातामहः, मातामही। पितामहः, पितामही, पितामहः, पितामही। मातुलः, मातुलानी, मातुलः, मातुलानी। और क्या बचा? भगिनेयः, उसका नहीं पता। भगिनी नहीं है। हाँ, भ्रातृयः, भ्रातृया, भ्रातृयः, भ्रातृया। पितृव्यः, पितृव्या, पितृव्यः, पितृव्या। स्पष्टमस्ति इदानीं? हाँ, एक छोटा सा खेल खेलेंगे, छोटा सा। मधुरमस्ति, लड्डुकमस्ति, मधुरमस्ति। दधि आम्लमस्ति। दधि कथमस्ति? दधि, दही, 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 दधी, दही, दधी। कथमस्ति? आंवला जानते हैं? आंवला, उसकी रुचि कैसी होती है? कषायः। तुरट होता है, तुरट। कषायः। आमलकं कषायः अस्ति। करेला अस्ति, करेला सतिक्त अस्ति। तिक्त, तिक्त, तिक्त। करेला कारवेलं तिक्तम् अस्ति। मरीचिका अस्ति, मरीचिका। मरीचिका तो जानते होंगे। मरीचिका कटु अस्ति। मरीचिका कटु अस्ति। हाँ, ऐसा है। और हाँ, विषह मैंने चखा नहीं आता, मैं तो बता देता। हाँ, वो सब जगह होता है। हाँ, लवणम, लवणम और नमक। हाँ, खारट, लवणम। हाँ, रुचिना मदामः। लवणम, मधुरम, आम्लम, तिक्तम, कटुः। से हो गया ना? और कषायः, कषायः। हाँ, इदानीं वर्णः वदामः। लवणम, लवणम, आंवला जो होता है ना, तुरटी, तुरटी अस्ति। हाँ, तत् रक्तवर्णः, रक्तवर्णः, लाल वर्णः। श्वेतवर्णः, व्हाइट। कृष्णवर्णः, हाँ, सावा कृष्ण। इदानीं कषायवर्णः वदामः। कषाय, कषाय कस्य भवति? ये जो होता है ना, इसको कषाय बोलते हैं। हाँ, इसको ही कषाय बोलेंगे। और पीतः वर्णः, येलो, पीतः, ये कैसे दिखता है? हाँ, हिरवा, हरितवर्णः, हरितवर्णः। ब्लू को नीलवर्णः। हाँ, नीललोहितः जाम्बा, नीललोहितः जाम्बा इत्युक्ते जम्बूफलमस्ति, जम्बूफलं, जामुन। ये कषाय आपने ब्राउन को बोला ना, हाँ, इसके पहले भी कषाय किसी भी यूज किया। रुचि है, ये वर्ण है, वो रुचि है। और धूसरः, जो भस्म लेता है, भस्म, उसके लिए धूसरः,
धूसरः वर्णः वदामः। धूसरः। पाटलवर्णः गुलाबी। पाटलवर्णः गुलाबी। अन्यत् किमस्ति? अस्तु, एते वर्णाः के वर्णाः? 12 वर्णाः सन्ति, पश्यामः। पुरातनं नूतनम्। आसन्दः नूतनः अस्ति। आसन्दः नूतनः अस्ति। नूतनं। पत्रं नूतनम् अस्ति। पत्रं नूतनम् अस्ति। उत्पीठिका पुरातनी अस्ति। एकवारं वदामः। पुरातनी नूतनी पुरातनी नूतनी पुरातनः नूतनः पुरातनः नूतनः पुरातनं नूतनं पुरातनं नूतनं। अभी वाक्य में जोड़ सकते हैं इसको। मम गृहे दूरदर्शनं पुरातनम् अस्ति। मम गृहे व्यजनं नूतनम् अस्ति। मम गृहे उत्पीठिका पुरातनी अस्ति। मम गृहे पेटिका नूतनी अस्ति। पुरातनी नूतनी पुरातनी नूतनी पुरातनी नूतनी। आपने पढ़िया ना? पुरातनः नूतनः पुरातनः नूतनं पुरातनं नूतनं पुरातनं। इदानीं स्पष्टमस्ति? हाँ, वाक्यं पुरातनी नूतनी पुरातनी नूतनं पुरातनं। कुपी अस्ति। कुप्यां किञ्चित् जलमस्ति। कुप्यां किञ्चित् जलमस्ति। सागरः जानन्ति? सागरः सागरे बहु जलमस्ति। बहु किञ्चित्। तथा एकवारं वदामः। बहु किञ्चित् बहु किञ्चित्। चषकः अस्ति। चषके किञ्चित् पानकम् अस्ति। चषके किञ्चित् पानकम् अस्ति। तत्र द्रोणी अस्ति। बकेट् द्रोणी। हाँ, द्रोण्यां बहु पानकम् अस्ति। बहु किञ्चित्। हाँ, तथा एकमेकं वाक्यं। छात्राः बहु जानन्ति। शिक्षकः किञ्चित् जानति। गृहे हाँ, बहु जनाः सन्ति। गृहे फलं किञ्चित् अस्ति। आपणे वृक्षे बहु अस्ति। बहु अस्ति। पुस्तकं बहु सन्ति। पुस्तके ज्ञानं किञ्चित् अस्ति। ग्रन्थे बहु ज्ञानम् अस्ति। मम गृहे भोजनं बहु खादति। अस्ति ना? नहीं तो हम सब आते उधर। हाँ। गृहे बहु खादामि अत्र किञ्चित् खादामि। वाक्य बोलो ना। संस्कृतं किञ्चित् जानामि। अन्यत् बहु जानामि। अहं मन्दिरे प्रसादं स्वीकरोमि। हाँ। अहं गृहे भोजनं खादामि। अच्छा, भोजन। प्रभु जी, मेरा नाम आपने सुना होगा। किंचित। उत्पीठिका अस्ति। कृपया कृपया दीर्घा अस्ति। मापिका जानन्ति? मापिका मापिका ह्रस्वा अस्ति। मापिका ह्रस्वा अस्ति। ह्रस्वा ह्रस्वा। हाँ, ह्रस्वा ह्रस्वा होता है ना? ह्रस्वा ह्रस्वा होता है। आपको नहीं आएगा, मुझे पता है। आप ह्रस्वा बोलेंगे, उसके बाद मैं सुधार करूंगा उसमें। ह्रस्वा बोलना। कृपया मैं जो बोलता हूँ वो सुनो। कृपया शांति को करो। ह्रस्वा एषा दीर्घा अस्ति। एषा उत्पीठिका। उत्पीठिका दीर्घा अस्ति। मापिका अस्ति। मापिका पट्टी। सा ह्रस्वा अस्ति। दण्डदीपः अस्ति। दीर्घः अस्ति। दण्डदीपः दीर्घः अस्ति। ध्वनिवर्धकः
ह्रस्वः अस्ति एकवारं वदामः ह्रस्व दीर्घ ह्रस्व दीर्घ ह्रस्वं दीर्घं ह्रस्वं दीर्घं ह्रस्वः दीर्घः ह्रस्वः दीर्घः वाक्यं ह्रस्वम् अस्ति ह्रस्वम् वातायनं उसको जवनिका दीर्घा अस्ति दूरदर्शनं ह्रस्वः प्रभु जी 2 दिन क्लास बढ़ाएंगे हाँ 30 तारीख को समाप्त करेंगे हम बहुत पीछे हैं ऋषिकेश अस्माकं ऋषिकेशः कृशः अस्ति अस्माकं ऋषिकेशः कृशः अस्ति शिक्षकः स्थूलः अस्ति शिक्षकः स्थूलः अस्ति एषः कथमस्ति इदम् एषः कथमस्ति कृशः शिक्षकः स्थूलः एकवारं वदामः स्थूलः कृशः स्थूलः कृशः लेकिन महिला होगी तो स्थूला कृशा स्थूला कृशा मायावती कथमस्ति स्थूला अस्ति सोनिया गांधी कथमस्ति कृशा अस्ति स्थूलः भीमः स्थूलः अस्ति अर्जुनः हनुमान कथमस्ति स्थूलः अस्ति हनुमान स्थूलः अस्ति सुग्रीवः कृशः अस्ति सः धृतराष्ट्रः कथमस्ति स्थूलः अस्ति धृतराष्ट्रः स्थूलः भीम को ऐसे पकड़ा था तो कम थोड़ी होगा विदुरः कृशः अस्ति हाँ गजः स्थूलः अस्ति हाँ मूषकः कृशः अस्ति हाँ उत्तमं हाँ कृशः स्थूलः हाँ हाँ वृषभः स्थूलः अस्ति अजः बोकड कृशः अहं कृशः अस्मि अहं स्थूलः अस्मि कृपया ना जब कोई वाक्य बोल रहा है तो बीच में मत बोला करिए परस्पर संभाषण कृपया मत कीजिए उपकार कीजिए मुझ पर अहं स्थूला अस्मि कृशा अस्ति उत्तमम् सा अस्ति भवति अस्ति जलकूपिका स्थूला अस्ति नहीं वो नहीं होता है वृक्षः स्थूला अस्ति ना वृक्ष में नहीं होता है वो केवल पुरुष में और महिला में प्राणी नहीं होता है सजीव हाँ सजीव में मतलब वृक्ष भी सजीव है ऐसा नहीं लेकिन सुदामा कृशः अस्ति बकासुरः स्थूलः हाँ सुदामा कृशः आसीत् बकासुरः स्थूलः आसीत् आसीत् हाँ कृशः आसीत् हाँ अहं स्थूला अस्मि मनोहरदास महोदय ऋषिकेशः कृशः हाँ एक बार वदामः कृशः क्या बोलना था स्थूलः कृशः स्थूलः कृशा स्थूला स्थूलः कृशः स्थूला कृशः अमिताभ बच्चन जानते सर्वे उन्नतः अस्ति सः उन्नतः अस्ति अहं वामनः अस्मि जयवीरो अस्ति जयः उन्नतः अस्ति वीरु वामनः अस्ति जयवीरो अमिताभ बच्चन धर्मेंद्र है ना अमिताभ बच्चन उन्नतः अस्ति धर्मेंद्रः वामनः अस्ति किंतु महिला उन्नता वामना उसमें भवनम उन्नतम वामन उन्नतः वामनः उन्नता वामना उन्नता वामना उन्नतम वामनम्
उन्नतं वामनं इदानीं वाक्यता वामना उन्नतं वामनं समुद्रः जानन्ति समुद्रः बृहत् अस्ति समुद्रः बृहत् अस्ति समुद्रः बृहत् अस्ति देशः लघु अस्ति देशः लघु अस्ति देशः कथमस्ति लघु अस्ति समुद्रः बृहत् अस्ति तडागः जानाति तलाव कथमस्ति लघु अस्ति एकवारं वदामः लघु बृहत् लघु बृहत् इदानीं प्रशांत महासागर बृहत् अस्ति भारत देश लघु अस्ति उत्तमम् अमेरिका बृहत् अस्ति भारतः लघु हाँ उत्तमं तदपि उत्तमं हाँ अन्यत् चाइना को चीन ही बोलेंगे बृहत् अस्ति भारतः लघु अस्ति उत्तमम् एशिया खंड खंड को क्या बोलते हैं द्वीपः खंड खंड ही बोलेंगे एशिया खंडः बृहत् अस्ति ऑस्ट्रेलिया खंडः लघु अस्ति उत्तमम् लघु अस्ति उत्तमम् वामनं अर्जुनः अस्ति अर्जुनस्य अपेक्षया भीमः स्थूलः आसीत् अर्जुनस्य अपेक्षया अर्जुनः स्थूलः आसीत् भीमः स्थूलः आसीत् भीमस्य अपेक्षया अर्जुनः कृशः आसीत् निशायाः अपेक्षया स्थूला अस्ति अन्यत् अपेक्षया हाँ उत्तमं हाँ कुंभकर्णस्य अपेक्षया कृशः अस्ति उत्तमं पुतनायाः अपेक्षया कृष्णः कृशः अस्ति हाँ अन्यत् संपत् प्रभु अपेक्षा अहं स्थूलः अस्मि उत्तमं तडागः लघु अस्ति हिमालयस्य अपेक्षया सह्याद्रि वामनः अस्ति उन्नतः तदपि उसका क्या है जयायाः अपेक्षया अमिताभः उन्नतः अस्ति तथा उत्तमं वनस्य अपेक्षा वाटिका लघु अस्ति मैं भूल गया गज से चूहा पतला रहता है गज हाथी एलिफेंट क्यों अपेक्षया इदानीं वदन्तु कलाकारः अस्ति अहं कलाकार इव अभिनयं करोमि अहं कलाकार इव अभिनयं करोमि इव सः दण्डदीपः अस्ति दण्डदीप इव दण्डदीपः अस्ति चित्रमस्ति चित्रम् इव चित्रम् अस्ति सेम् इव व्यजन इव व्यजनम् अस्ति भीम इव ताकतवर अस्ति स्थूलः तथा इव अर्जुन इव कर्णः धनुर्धारी आसीत् इव तथा भीम इव घटोत्कचः स्थूलः आसीत् शूरः वीरः शिशुपाल इव योद्धा आसीत् अर्जुन इव एकलव्य धनुर्धारी आसीत् हाँ अन्य बोलेंगे यू बलवान हाँ अर्जुन एव कर्णः दानशूर अस्ति महाभारत इव ग्रन्थं नास्ति महाभारत इव ग्रन्थः नास्ति उत्तमम् अन्यत् दुर्योधन इव भीम गदाधारी अस्ति हाँ दुर्योधन इव भीम
गदाधारी आसीत् उत्तमं हा वदन्तु इव रामसेतुः जानन्ति रामसेतुः सर्वे जानन्ति तादृशः सेतुः नास्ति कीदृशः तादृशः रामसेतु जानते हैं उसके जैसा सेतु नहीं है ठीक है अभी तादृशः सेतुः नास्ति एतादृशः बालकः नास्ति एकवारं वदामः तादृशः तादृशी तादृशं तादृशः तादृशी तादृशं एतादृशः एतादृशी एतादृशं एतादृशः एतादृशी एतादृशं तादृशः तादृशी तादृशं वाक्यं भागवतम इव ग्रंथ तादृशः ग्रन्थः नास्ति तादृश ग्रंथ नास्ति तादृशः ग्रन्थः भागवत अस्ति भागवत सदृशः ग्रन्थः नास्ति तादृशः वदामः भागवत अस्ति तादृशः ग्रन्थः नास्ति गंगा अस्ति तादृशी नदी नास्ति उत्तमम् तादृशं संस्कृत शिक्षण हाँ संस्कृत भाषा तादृशं भाषा नास्ति हाँ तादृशी भाषा नास्ति हाँ तादृशी न वदामः एतादृशी वदामः अभी एतादृशी भाषा नास्ति द्वितीय भाषा नास्ति हाँ लता मंगेशकर तादृशी गायिका नास्ति हाँ तादृशी गायिका नास्ति राधा गोपीनाथ मंदिर तादृशी एतादृशं मन्दिरं नास्ति एतादृशं मंदिरं नास्ति उत्तमं गंगा दृश्ये तादृशी नदी नास्ति नो चेत् एतादृशं वदामः तादृशः भीमः नास्ति तादृशः अर्जुनः नास्ति तादृशा गंगा नास्ति तादृशी गंगा नास्ति तादृशं मन्दिरं नास्ति एतादृशः गौतमः नास्ति एतादृशः शिक्षकः नास्ति ऐसा भी बोल सकते डायरेक्ट चलेगा ऐसा हाँ केवल नाम जोड़ना है राम दृश्य मर्यादा पुरुषोत्तम नास्ति हाँ राम सदृशः मर्यादा पुरुषोत्तम जैसे इसके जैसा राजीव दीक्षित तादृशः राजीव दीक्षित नास्ति तादृशः राजीव दीक्षित नास्ति हाँ तादृशः नेता नास्ति तादृशः वक्ता नास्ति तादृशः उत्तमः पुरुषः नास्ति तादृशः मार्गदर्शकः नास्ति ऐसा भी हो सकता है भारत उसके गुण बताने दोष गुण किसी कुछ भी बताओ भारत तादृश देश नास्ति हाँ भारतमस्ति तादृशः देशः नास्ति हाँ कृष्ण तादृशं भगवान् कृष्णः अस्ति तादृशः कृष्णः नास्ति तादृशः भगवान नास्ति ऐसे समझ में है पहले बोलना है मतलब दीप है पहले कृष्ण है उसके जैसा नहीं है तो कृष्णः अस्ति तादृशः कृष्णः नास्ति वृंदावन तादृशी तादृशं नगरं नास्ति नो चेत् वृंदावन नगरी है ना तादृशी नगरी नास्ति द्रौपदी अस्ति तादृशी नास्ति तादृशी महिला नास्ति जानी तादृशी सखी नास्ति अच्छा अने हाँ एक बार वदामः तादृशः हाँ तादृशः तादृशी तादृशं एतादृशः एतादृशी एतादृशम् अहं पाठयितुम् आगच्छामि अहं पाठयितुम् आगच्छामि भवान् किमर्थम् आगच्छति पठितुम् आगच्छति किमर्थं पठितुं किं कर्तुम् आगच्छति पठितुम् आगच्छति भोजनालयं गच्छामः अर्थम है ना पठनार्थम गमनार्थम उसके अर्थम की जगह तुम लगाना आपने क्या बोला आप पठितुं हाँ भवती पठितुम् आगच्छति अहं पाठयितुम् आगच्छामि पढ़ना और पढ़ना हाँ तथा अहं ज्ञातुम् आगतवान् आगच्छामि उत्तमं हाँ तथा
आप किस लिए आते हो यहाँ पर? अहम श्रोतुम तो वही अहम श्रोतुम अहम श्रोतुम आगच्छामि। उत्तम। प्रार्थनां कर्तुम आगच्छामि। जो अंतिम पंक्ति है ना, अंतिम पंक्ति उसमें देखिए, अहं श्रुतोनम आगच्छामि। अहम श्रोतुम आगच्छामि, नतुम आगच्छामि। दर्शनं कर्तुम गच्छामि। हाँ, अहं संस्कृतमर्तुम आगच्छामि। उत्तमम्। अहं ज्ञानं मेलितुम् आगच्छामि। उत्तमम्। अहम प्रसादं खादितुम् आगच्छामि। उत्तमम्। पठितुं मंदिरम् आगच्छामि। हाँ, और कुछ, और कोई? लेखितुम् आगच्छामि। हाँ, अहं लेखितुम् आगच्छामि। लेखितुम् आगच्छामि। हाँ, अहं नेत्रं मेलितुम् आगच्छामि। नेत्रं मेलितुम् आगच्छामि। हाँ, अन्यत्? ज्ञातुम् आगच्छामि। अहं क्रीडितुम् क्रीडितुम् आगच्छामि। झटिति क्रीडितुम् आगच्छामि। हाँ, अश्विनी। अहं संस्कृतं श्रोतुम् श्रोतुम् आगच्छामि। हाँ।